सदयं हृदयं यस्य भाषितं सत्यभूषितं कायः परहिते यस्य कलिस्तस्य करोति किम्। सदयं हृदयं यस्य भाषितं सत्यभूषितं कायः परहिते यस्य कलिस्तस्य करोति किम्। सदयं हृदयं यस्य भाषितं सत्यभूषितं कायः परहिते यस्य कलिस्तस्य करोति किम्। सदयं सदयं हृदयं हृदयं यस्य यस्य भाषितं भाषितं सत्यभूषितं सत्यभूषितं कायः कायः परहिते परहिते यस्य यस्य कलिस्तस्य कलिस्तस्य करोति करोति किम्। किम्। सदयं हृदयं यस्य सदयं हृदयं यस्य सदयं हृदयं यस्य भाषितं सत्यभूषितं भाषितं सत्यभूषितं भाषितं सत्यभूषितं कायः परहिते यस्य कायः परहिते यस्य कायः परहिते यस्य कलिस्तस्य करोति किम्। कलिस्तस्य करोति किम्। कलिस्तस्य करोति किम्। सदयं हृदयं यस्य भाषितं सत्यभूषितं सदयं हृदयं यस्य भाषितं सत्यभूषितं सदयं हृदयं यस्य भाषितं सत्यभूषितं कायः परहिते यस्य कलिस्तस्य करोति किम्। कायः परहिते यस्य कलिस्तस्य करोति किम्। कायः परहिते यस्य कलिस्तस्य करोति किम्। सदयं हृदयं यस्य भाषितं सत्यभूषितं कायः परहिते यस्य कलिस्तस्य करोति किम्। सदयं हृदयं यस्य भाषितं सत्यभूषितं कायः परहिते यस्य कलिस्तस्य करोति किम्। सदयं हृदयं यस्य भाषितं सत्यभूषितं कायः परहिते यस्य कलिस्तस्य करोति किम्। सदयं हृदयं यस्य भाषितं सत्यभूषितं कायः परहिते यस्य कलिस्तस्य करोति किम्।